अथ 62तमः सर्गः। एवम् तु क्रुद्धया राजा राममात्रा सशोकया श्रावितः परुषम् वाक्यम् चिन्तयामास दुःखितः। चिन्तयित्वा स च नृपो मोहव्याकुलितेन्द्रियः अथ दीर्घेण कालेन संज्ञामापपरन्तपः। स संज्ञामुपलभ्यैव दीर्घमुष्णम् च निःश्वसन् कौसल्याम् पार्श्वतो दृष्ट्वा ततश्चिन्तामुपागमत्। तस्य चिन्तयमानस्य प्रत्यभात् कर्म दुष्कृतम् यदनेन कृतम् पूर्वमज्ञानाच्छब्दवेधिना। अमनास्तेन शोकेन रामशोकेन च प्रभुः द्वाभ्यामपि महाराजः शोकाभ्यामभितप्यते। दह्यमानस्तु शोकाभ्याम् कौसल्यामाह दुःखितः। वेपमानोऽञ्जलिम् कृत्वा प्रसादार्थमवाङ्मुखः। प्रसादये त्वाम् कौसल्ये रचितोऽयम् मयाञ्जलिः। वत्सला चानुशंसा च त्वम् हि नित्यम् परेष्वपि। भर्ता तु खलु नारीणाम् गुणवान् निर्गुणोऽपि वा। धर्मम् विमृशमानानाम् प्रत्यक्षम् देवि दैवतम्। सा त्वम् धर्मपरा नित्यम् दुष्टलोकपरावरा। नार्हसे विप्रियम् वक्तुम् दुःखितापि सुदुःखितम्। तद्वाक्यम् करुणम् राज्ञः श्रुत्वा दीनस्य भाषितम्। कौसल्या व्यथुजद्बाष्पम् प्रणालीव नवोदकम्। सा मूर्ध्नि बद्ध्वा रुदती राज्ञः पद्ममिवाञ्जलिम्। सम्भ्रमादब्रवीत्रस्तात् परमाणाक्षरम् वचः। प्रसीद शिरसा याचे भूमौ निपतितास्मि ते। याचितास्मि हता देव क्षन्तव्याहम् न हि त्वया। नैषा हि सा स्त्री भवति श्लाघनीयेन धीमता। उभयोर्लोकयोर्लोके पत्या या सम्प्रसाद्यते। जानामि धर्मम् धर्मज्ञत्वाम् जाने सत्यवादिनम्। पुत्रशोकार्तया तत्तु मया किमपि भाषितम्। शोको नाशयते धैर्यम् शोको नाशयते श्रुतम्। शोको नाशयते सर्वम् नास्ति शोकसमो रिपुः। शक्यमापतितः सोढुम् प्रहारो रिपुहस्ततः। सोढुमापतितः शोकः सुसूक्ष्मोऽपि न शक्यते। वनवासाय रामस्य पञ्चरात्रोऽत्र गण्यते। यः शोकहतहर्षायाः पञ्चवर्षोपमो मम। तम् हि चिन्तयमानायाः शोकोऽयम् हृदि वर्धते। नदीनामिव वेगेन समुद्रसलिलम् महत्। एवम् हि कथयन्त्यास्तु कौसल्यायाः शुभम् वचः। मन्दरश्मिरभूत् सूर्यो रजनी चाभ्यवर्तत। अथ प्रह्लादितो वाक्यैर्देव्या कौसल्यया नृपः। शोकेन च समाक्रान्तो निद्राया वशमेयिवान्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 62तमः सर्गः।